अथैकाशीतितमः सर्गः। विज्ञायतु मनस्तस्य राघवस्य महात्मनः स निवृत्याहवात् तस्मात् प्रविवेश पुरम् ततः सोऽनुस्मृत्यवधम् तेषाम् राक्षसानाम् तरस्विना क्रोधताम् रेक्षणः शूरो निर्जगामाथ रावणिः स पश्चिमेन द्वारेण निर्ययौ राक्षसैर्वृतः इन्द्रजित्सु महावीर्यः पौलस्त्यो देवकण्टकः इन्द्रजित्तु ततो दृष्ट्वा भ्रातरौ रामलक्ष्मणौ रणायाभ्युद्यतौ वीरौ मायाम् प्रादुष्करोत्तदा इन्द्रजित्तु रथे स्थाप्य सीताम् मायामयीम् तदा बलेन महता वृत्य तस्यावधमरोचयत् मोहनार्थम् तु सर्वेषाम् बुद्धिम् कृत्वा सुदुर्मतिः हन्तुम् सीताम् व्यवसितो वानराभिमुखो ययौ तम् दृष्ट्वा त्वभिनिर्यान्तम् सर्वे ते काननौकसः उत्पेतुरभिसङ्क्रुद्धाः शिलाहस्तायुयुत्सवः हनूमान् पुरतस्तेषाम् जगामकपिकुञ्जरः प्रगृह्य सुमहच्छृङ्गम् पर्वतस्य दुरासदम् सददर्श हतानन्दाम् सीतामिन्द्रजितो रथे एकवेणीधराम् दीनामुपवासकृशाननाम् परिक्लिष्टैकवसनाममृजाम् राघवप्रियाम् रजोमलाभ्यामालिप्तैः सर्वगात्रैर्वरस्त्रियम् ताम् निरीक्ष्य मुहूर्तम् तु मैथिलीमध्यवस्य च बभूवाचिरदृष्टा हि तेन सा जनकात्मजा अब्रवीत्ताम् तु शोकार्ताम् निरानन्दाम् तपस्विनीम् दृष्ट्वा रथस्थिताम् दीनाम् राक्षसेन्द्रसुतश्रिताम् किम् समर्थितमस्येति चिन्तयन् स महाकपिः सह तैर्वानरश्रेष्ठैरभ्यधावत रावणिम् तद्वानरबलम् दृष्ट्वा रावणिः क्रोधमूर्च्छितः कृत्वा विकोशम् निस्त्रिंशम् मूर्ध्नि सीतामकर्षयत् ताम् स्त्रियम् पश्यताम् तेषाम् ताडयामास राक्षसः क्रोशन्तीम् राम रामेति मायया योजिताम् रथे गृहीतमूर्धजाम् दृष्ट्वा हनूमान् दैन्यमागतः दुःखजम् वारिनेत्राभ्यामुत्सृजन् मारुतात्मजः ताम् दृष्ट्वा चारु सर्वाङ्गीम् रामस्य महिषीम् प्रियाम् अब्रवीत्परुषम् वाक्यम् क्रोधाद्रक्षोऽधिपात्मजम् दुरात्मन्नात्मनाशाय केशपक्षे परामृशः ब्रह्मर्षीणाम् कुले जातो राक्षसीम् योनिमाश्रितः धिक्त्वाम् पापसमाचारम् यस्य ते मतिरीदृशी नृशंसा नार्य दुर्वृत्तक्षुद्रपापपराक्रमा अनार्यस्येदृशम् कर्म घृणा तेनास्ति निर्घृणा श्रितागृहाच्च राज्याच्च रामहस्ताच्च मैथिली किम् तवैषापराद्धा हि यदेनाम् हंसि निर्दया सीताम् हत्वा तुलचिरम् जीविष्यसि कथञ्चन वधार्हकर्मणा तेन मम हस्तगतो ह्यसि ये च स्त्रीघातिनाम् लोकालोकवध्यैश्च कुत्सिताः इह जीवितमुत्सृज्य प्रेत्य तान् प्रतिलप्स्यसे इति ब्रुवाणो हनुमान् सायुधैर्हरिभिर्वृतः अभ्यधावत्सु सङ्क्रुद्धो राक्षसेन्द्रसुतम् प्रति आपतन्तम् महावीर्यम् तदनीकम् वनौकसा रक्षसाम् भीमकोपानामनीकेन न्यवारयत् सताम् बाणसहस्रेण विक्षोभ्य हरिवाहिनीम् हनूमन्तम् हरिश्रेष्ठमिन्द्रजित् प्रत्युवाचः सुग्रीवस्त्वम् च रामश्च यन्निमित्तमिहागताः ताम् वधिष्यामि वैदेहीमद्यैव तव पश्यतः इमाम् हत्वा ततो रामम् लक्ष्मणम् त्वाम् च वानर सुग्रीवम् च वधिष्यामि तम् चानार्यम् विभीषणम् न हन्तव्या स्त्रियश्चेति यद्ब्रवीषि प्लवङ्गमा पीडाकरममित्राणाम् यच्च कर्तव्यमेव तत् तमेव मुक्त्वा रुदतीम् सीताम् मायामयीम् च ताम् शितधारेण खड्गेन निजघानेन्द्रजित् स्वयम् यज्ञोपवीतमार्गेण छिन्ना तेन तपस्विनी
सा पृथिव्याम् पृथुश्रोणी पपात प्रियदर्शना तामिन्द्रजित्स्त्रियम् हत्वा हनूमन्तमुवाचः मया रामस्य पश्येमाम् प्रियाम् शस्त्रनिषूदिताम् एषा विशस्ता वैदेही निष्फलो वः परिश्रमः ततः खड्गेन महता हत्वा तामिन्द्रजित् स्वयम् हृष्टः सरथमास्थाय ननाद च महास्वनम् वानराः शुश्रुवुः शब्दमदूरे प्रत्यवस्थिताः व्याधितास्यस्य नदतस्तद्दुर्गम् संश्रितस्य तु तथा तु सीताम् विनिहत्य दुर्मतिः प्रहृष्टचेताः स बभूव रावणिः तम् हृष्टरूपम् समुदीक्ष्य वानरा विषण्णरूपाः समभिप्रदुद्रुवुः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 81तमः सर्गः।